ಅಲಮೇಲ್ ಮಂಗ ಪಾಹಿ, ಅಲಮೇಲ್ ಮಂಗ ಪದ್ಮೋದ್ಭವೆ ಪಾಹಿ, ಅಲಮೇಲ್ ಮಂಗ ಎಂಬುದಾಗಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರನ್ನು ಭಜಿಸುತ್ತಾ ಇದು ತಾಯಿಯ ಶ್ರೇಷ್ಠವಾಗಿರತಕ್ಕಂತಹ ಉತ್ಸಾಹವರ್ಧಕವಾಗಿರತಕ್ಕಂತಹ ಮನಸ್ಸಿಗೆ ಮುದವನ್ನು ನೀಡತಕ್ಕಂತಹ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಆರಂಭವಾಗ್ತಾ ಇದೆ. ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ತಾಯಿಗೆ ಪ್ರತಿನಿತ್ಯವೂ ಕೂಡ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅರ್ಚಕವರೇಣ್ಯರು ಭಕ್ತರ ಪರವಾಗಿ ನೆರವೇರಿಸಿಕೊಡುವಂತಹದ್ದು. ಅದರಲ್ಲಿ ಬಂದ ಭಕ್ತರಿಂದ ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿ ನಂತರ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದೊಂದಿಗೆ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸ್ತಾ ಇದ್ದಾರೆ. ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಪೂರ್ಣಗೊಳಿಸ್ತಾ ಇದ್ದಾರೆ. ಆ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮ ಪೂರ್ಣವಾದ ನಂತರ ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ, ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೂ ಕೂಡ ಕಂಕಣವನ್ನು ಕಟ್ಟಿ ಯಜ್ಞೋಪವೀತವನ್ನು ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಅರ್ಪಿಸುತ್ತಾರೆ ಕಲ್ಯಾಣೋತ್ಸವದ ಅಂಗವಾಗಿ. ತದನಂತರ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವಿರುತ್ತದೆ. ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ಹರಿವಾಣ, ಅದರ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿಯನ್ನು ಇರಿಸಿ ಆ ತೆಂಗಿನಕಾಯಿಯ ಮೇಲೆ ಆ ಹಾರ ಬರುವಂತೆ ಮಾಡಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಕಟ್ಟಕಡೆಯಲ್ಲಿ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ಆ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಕೂಡ ಅರ್ಪಿಸಿ ಮಂಗಳಕರವಾದಂತಹ ಆ ಕನ್ಯಾದಾನ ಅನ್ನುವ ಕೈಂಕರ್ಯವನ್ನು ಪೂರ್ಣಗೊಳಿಸುತ್ತಾರೆ. ಅದಾದ ನಂತರ 33 ಕೋಟಿ ದೇವತೆಗಳ ಪ್ರತಿನಿಧಿಯಾಗಿ ಅಗ್ನಿಕುಂಡದಲ್ಲಿ ಅಗ್ನಿಯ ಪ್ರತಿಷ್ಠೆಯನ್ನು ಮಾಡಿ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಮಾಂಗಲ್ಯದ ಧಾರಣೆ, ಕರ್ಪೂರ ನೀರಾಜನದ ಸಮರ್ಪಣೆ, ಅಕ್ಷತಾರೋಪಣೆ, ಮಾಲಾ ಪರಿವರ್ತನೆ ಎಲ್ಲ ಕೈಂಕರ್ಯಗಳನ್ನು ನಾವು ವೀಕ್ಷಿಸಲಿದ್ದೇವೆ. ಅರ್ಚಕ ವರೇಣ್ಯರು ಬಹಳ ಭಕ್ತಿಯಿಂದ ಕಾರ್ಯಕ್ರಮವನ್ನು ಪಾಂಚರಾತ್ರ ಆಗಮುಕ್ತ ಪ್ರಕಾರವಾಗಿ ನೆರವೇರಿಸಿಕೊಡುತ್ತಾರೆ. ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸುತ್ತಾರೆ. ಕೇಳಿ. पत्यं पवित्रं ततोऽध्यापकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्मपुनीमहे इंद्रस्वनीति सहमा पुनातो वरुणः समीक्षा नमो राजा प्रमृणाभिः पुनातु मां जातवेदामोर्जयन्त्या पुनातो भवस्वः संयोरावृणीमहे यज्ञाय यज्ञपतये दैवे स्वस्तिरस्तुनः निर्मानुषेभ्यः ध्वंजिगातु भेषजं तन्नो अस्त्वद्विपदे चतुष्पदे ओम शांति शांति शांति। ब्रवन्ने सोमं राजानं अनामा इति सः अब्रवीदेवरं वृणैः मदग्राः मद अग्राहाय महाग्राहाग्रान्दैः इति तस्मात् इन्द्रवायवाग्रा इत्यैन्द्रवायवाग्राहाग्राः गृह्यन्ते ताम् अघ्नन्ने सः
अपूयते तं देवाः नावेदे अरुष्णवन्नेते वायुम् अब्रवन् इमां नः स्वदया इति सः अब्रवीत् वरं वृणये मद्देवत्यानीति मद्देवत्यानि एव महापात्राणि उच्यन्ते इति तस्मात् नानादेवत्यानीति नानादेवत्यानि सन्ति वायव्यानि उच्यन्ते तं येभ्यः वायुः एव अस्वदयते तस्मात् यदे पूयते तदे प्रभाते इति प्राभाते भीति सन्ति वायुः हि तस्य भवयिता तस्य विग्रहणमिति विग्रहणं न अविन्दन्ने अदितिः अब्रवीत् वरं वृणये अथ मया आवीति गृह्णे त्वावद्देवदेवत्या इति मदे देवत्याः एव वः सोमाः सन्नाः असन्ने इति उपयामगृहीतगित्युपयाम गृहीतः असीति आहारिति देवत्या इत्यति देवत्याः तेन यानिः दारुमयानीति दारुमयानि पात्राणि अस्यैतानि योनेः सम्भूतानि भूतानि यानि मृण्मयानीति मृण्मयानि साक्षादिति साक्षात् तानि अस्यै तस्मात् एवम् आहावाक् वै पराजे अव्याकृतेत्यवि आकृताः अवदते ते देवाः इन्द्रम् अब्रुवन् इमां नः वाचं व्याकुर्विति वि आकुरु इति सः अब्रवीत् वरं वृणये मह्यं च एव वायवे च वायवे च सः गृह्याते तस्मात् एव एषः वायवे च सः गृह्याते इति तस्मात् ऐन्द्रवायवैत्यै इन्द्रवायवः सः गृह्यते इन्द्रः मध्यतः अवक्रम्येत्यवक्रम्य व्याकरोदिति आकरोत् तस्मात् इयं व्याकृतेति वि आकृता वाक् उच्यते तस्मात् सकृतेन्द्राय यतः लिख्यते द्वे वायवे द्वौ हि सह परौ अवृणीता मित्रं देवाः अब्रवन् सोमं राजानं हनाम इति सः ब्रवीत् नाहं सर्वस्य वै अहं मित्रम् अस्तु इति सः अब्रवीत् वरं वृणये पयामा एव इति सः मित्रं देवाः अब्रवन् सोमं राजानं हनाम इति सः अब्रवीत् नाहं सर्वस्य वै अहं मित्रम् अस्तु इति सः अब्रवीत् परं वृणये नाम तम् अब्रुवन् न अहं सर्वस्य वै अहं मित्रम् अस्मि इति अनाम एव इति सः अब्रवीत् वरं वृणीः पगिता एवामेः सोमं सेनन् इति तस्मात् मैत्रा वरुणमिति मैत्रा वरुणं पगिता सेनन्ति तस्मात् वसवः अवेति अक्रामन् मित्रः सन् क्रूरः अकः इति क्रूरम् इव खलु वै एषः करोति यः सोमेन यजते तस्मात् वसवः अवेति ग्रामन्ति यदि मैत्रा वरुणमिति मैत्रा वरुणम् पयसा सेनाति पशुभिरिति पशुभिः एव मित्रम् समर्थयतीति समर्थयति पशुभिरिति पशुभिः यजमानम् पुरा खलु वा एवं मित्रः अवेति मते क्रूरः चक्रुषः पशवः क्रमिष्यन्ति इति तस्मात् एवम् अवृणीता वरुणं देवाः अब्रुवन् सोमं राजानं प्रजा अकुंस भवेत्यकुंसा भुवा सोमं राजानं हनाम इति सः अब्रवीत् वरं वृणये मह्यं च एव एषः मित्राय च सः इति तस्मात् मैत्रा वरुण इति मैत्रा वरुणः सः लिख्यते तस्मात् राज्ञा राजानम् अकुंस भवेत्यकुंसा भुवा घन्ति वैश्येन वैश्यं सूत्रेण सूत्र वै इदं
देवानानक्तम् आसीत् व्यावृतमित्यवि आवृतं ते देवाः मित्रावरुणा विधि मित्रावरुणौ अब्रुवन् इदं नहामीति वासयतम् इति तौ अब्रूतामरं वृणावहै एकः एव आवरे पूर्वः ग्रहः विख्यातै इति तस्मात् ऐन्द्रवायवगित्यै इन्द्रवायवः पूर्वः मैत्रावरुणादिति मैत्रावरुणाद् विख्यते प्राणापानामिति प्राणापानौ हि यतौ यते उपागस्वन्तर्यामावित्युपागंसो अन्तर्यामौ मित्राः अजनयते वरुणः रात्रिं तथा वै इदं वीति औच्यते यते मैत्रावरुण इति मैत्रावरुणः विद्यते व्यश्या इति वि ओष्ट्यै यज्ञस्याजिरः अच्छिद्यता ते देवाः अश्विनौ अब्रवन् भिषजो वै सः इदं यज्ञस्याजिरः प्रतीति दत्तं इति तौ अब्रूता अम्बरं वृणामहे ग्रहः एव नौ अत्र अवीति गृह्यताम् इति ताभ्याम् एताम् आश्विनम् अगृह्णन् ततः वै तौ यज्ञस्याजिरः प्रतीति अदत्ताम् यत् आश्विनः निक्यते यज्ञस्य निष्कृत्य इति निकृत्यै तौ देवाः अब्रुवन् अपूतौ वै इमौ मनुष्यचरामिति मनुष्याचरौ भेषजौ इति स्पाहते ब्राह्मणेन भेषजां न कार्यम् अपूतः हि एषः अमेध्यः यः भिषक्तौ बहिष्पवमानेनेति बहिष्पवमानेन भवयित्वा ताभ्याम् एतम् आश्विनम् अगृह्णन् तस्मात् बहिष्पवमान इति बहिष्पवमाने कृते आश्विनः गृह्यते तस्मात् एवं बहिष्पवमान इति बहिः पवमानः उपसत्य इत्युपसत्यः पवित्रं वै बहिष्पवमान इति बहिः पवमानः आत्मानम् एव प्रकृते तयोः त्रेधा भैषज्यं वीनीति अदधुः अग्नौ तृतीयाम् अप्सिष्टपुरुषो तृतीयां ब्राह्मणे तृतीयां तस्मात् उपनिधायेत्युपनिधाय ब्राह्मणं दक्षिणतः निषाद्येति निषाद्य भेषजं कुर्यात् यावत् एव भेषजं तेन करोति समर्थकमिति सामर्थकम् अस्या कृतं भवति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात् एकपात्रा इत्येकपात्राः द्विदेवत्या इति द्विदेवत्याः लिख्यन्ते द्विपात्रा इति द्विपात्राः हूयन्ते इति यत् एकपात्रा इत्येकपात्राः गृह्यन्ते तस्मात् एकः अन्तरतः प्राण इति प्राणः द्विपात्रा इति द्विपात्राः हूयन्ते तस्मात् द्वौ द्वौ प्राणा इति प्राणाः प्राणा इति प्राणाः वै एते यत् द्विदेवत्या इति द्विदेवत्याः वसवः इडा यत् इडाः पूर्वाः द्विदेवत्येभ्य इति द्विदेवत्येभ्यः वक्वयेतेत्युपवयेत वसुभिरिति वसुभिः प्राणानिति प्राणान् अन्तः दधीत प्रमायुक इति प्रायुकः देवत्यानिति द्विदेवत्यान् भक्षयित्वा वैदे क्वयते प्राणानिति प्राणान् एव आत्मन् हित्वा वसोन् वैदे क्वयते वाग्वै ऐन्द्रवायवैत्यैन्द्राजवः चक्षो मैत्रावरुण इति मैत्रावरुणः श्रोत्रम् आश्विनः पुरस्तात् ऐन्द्रवायवमित्यैन्द्राजवं भक्षयति तस्मात् पुरस्तात् वाचा वदति पुरस्तात् मैत्रावरुणमिति मैत्रावरुणं तस्मात् पुरस्तात् चक्षुषा कस्यति सर्वदा परिहारमिति परिहारम् आश्विनं तस्मात् सर्वतः श्रोत्रेण प्राणानिति प्राणाः वै एते यत् द्विदेवत्या इति द्विदेवत्याः रिक्तानि पात्राणि साधयति तस्मात् अरिक्ताः अन्तरतः प्राणा इति प्राणाः यतः खलु वै यज्ञस्य
विततस्येति विततस्य न क्रियते तद् अन्विति रक्षागुंसि अवेति चरन्ति यद् रिक्तानि पात्राणि साधयति क्रियमाणम् एवादते यज्ञस्याशये रक्षतामन्वचाराय चरणो अवचाराय दक्षिणस्याः विधानस्येति हविधानस्य उत्तरस्यामित्युत्तरस्यामर्तन्यां साधकति वाचि एव वाचं दधाति यदि तृतीयसमाधिपरीति यज्ञस्य सन्तत्या इति सन्तत्ये बृहस्पतिः देवानां रोहितगिति पुरः हितः आसीत् षण्डामर्काविति षण्डामर्कौ असुराणां ब्रह्मण्वन्त इति ब्रह्मण्यवन्तः देवाः आसन्ने ब्रह्मण्वन्त इति ब्रह्मण्यवन्तः असुराः ते अन्यः अन्यं न शक्नुवन् अभिभवितुमित्यभिभवितुं ते देवाः षण्डामर्काविति षण्डामर्कौ वेदे अमन्त्रयन्त तौ अब्रूतामरं वृणामहे ग्रहो एव नौ अत्र वेदे चेतामिति ताभ्याम् एतौ शुक्रामन्थिरामिति शुक्रामन्थिरौ अगृह्णन् तदा देवाः अभवन् वरेते असुराः यस्य एवं विदुषः शुक्रामन्थिरामिति शुक्रामन्थिरौ गृह्येते इति भवति आत्मना वरेति अस्य भ्रातृजः भवति तौ देवाः वनुद्येत्यपनुद्य आत्मने इन्द्राय जुहवुः अपनुद्धा विद्यपनुतो षण्डामर्काविति षण्डामर्कौ सह अमुना इति ब्रूयात् यां विद्यात् यम् एव द्वेष्टि तेन येनौ सह अवेति नुदते सः प्रथमः संकृतिरिति संकृतिः विश्वकर्मेति विश्वकर्मः इति एव येनौ आत्मने इन्द्राय अजुहवुः इन्द्रः हि एतानि रूपाणि करिक्रत् अचरत् असौ वै आदित्यः चन्द्रमाः मनसि अभिगृह्येत्यभिगृह्य प्राञ्चौ निर्दिक्रामतः तस्मात् प्राञ्चौ यन्तौ न पश्यन्ति प्रत्यञ्चौ आवृत्य जुहुतः तस्मात् प्रत्यञ्चौ यन्तौ पश्यन्ति चक्षुषी इति वै एते इति यज्ञस्य यते शुक्रामन्थिनाविति नासिका उत्तरवेदिरित्युत्तरवेदिः अभितः परिक्रम्येति परिक्रम्य जुहुतः तस्मात् अभितः नासिका चक्षुषी इति तस्मात् चक्षुषी इति विधृते इति विधृते सर्वतः परीति ग्रामतः रक्षसाम् अपहत्या इत्यपहत्ये देवाः वै याः आहुतिरित्याहुतिः अजुहवुः ये पुरस्तात् असुराः आसन् तान् ताभिः प्रेति
अवेति अनुदन्ता प्राचीः अन्याः आहुतय इत्याहुतयः हूयन्ते प्रत्यञ्चौ शुक्रामन्थिनामिति शुक्रामन्थिनो पश्चात् च एव पुरस्तात् च यजमानः भ्रातृव्यान् प्रेति नुदते तस्मात् पराजीः प्रजा इति प्राजाः प्रेति वीयन्ते प्रतीजीः जायन्ते शुक्रामन्थिनामिति शुक्रामन्थिनौ वै अन्विति प्रजा इति प्राजाः प्रेति जायन्ते अत्रीः च आद्याः सुवीरा इति सुवीराः प्रजा इति प्राजाः प्रजनयन्निति प्राजनयन् परीति शुक्रः शुक्रशोचिषेति शुक्राशोचिराः सुप्रजा इति सुप्रजाः प्रजा इति प्राजाः प्रजनयन्निति प्राजनयन् परीति मन्थी मन्थिशोचिषेति मन्थिशोचिषा इति आह एताः वै सुवीरा इति सुवीराः याः अत्रीः एताः सुप्रजा इति सुप्रजाः याः आद्याः यः एवं वेद अत्री अस्य प्रजेति प्राजा जागते न आद्या प्रजापतेरिति प्रजापतेः अक्षि अश्वयते तत् वरेति अवदते तत् विगङ्गतमिति विगङ्गतम् प्रेति अविजते तत् विगङ्गत इति विगङ्गतेः न अरमता तत् यवं प्रेति अविजते तत् यवे अरमता तत् यवस्यायवत्वमिति यवात्वं यदे वैगङ्गतम् मन्थिपात्रमिति मन्थिपात्रम् भवति शक्तुभिरिति शक्तुभिः श्रीणाति प्रजापतेरिति प्रजापतेः एवातत् चक्षुहोतमिति भरति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात् मन्थिपात्रमिति मन्थिपात्रं सदा न अश्नुतेः इति आत्मपात्रमित्यात्मपात्रं हि इति ब्रूयात् यत् अश्नुवीता अन्धः अर्थयोः स्यात् आत्म्यो यदि ऋच्छेत् तस्मात् न अश्वतेः देवाः वै यत् यज्ञे अकुर्वता तत् असुराः अकुर्वता ते देवाः ग्रयणाग्राणे ग्रहाणे अपश्यते तान् अगृह्णता ततः वै ते अग्रं परीति आयन् यस्य एवं विदुरा आग्रयणाग्रा इत्याग्रगणाग्राः ग्रहाः गृह्यन्ते अग्रम् एव समानानां परीति एति रुग्णवत्येति रुग्णावत्याः भ्रातृयवत इति भ्रातृयावतः गृह्णीयाते भ्रातृयस्य एव रुक्त्वा अग्रं समानानां परीति एति ये देवाः दिवि एकादशात्था इति आह एतावती वै देवताः देवायनम् सर्वाभ्यः गृह्णाति एषा ते योनिः विश्वेभ्यः देवेभ्यः इति आह वैश्वदेव इति वैश्वदेवः हि एषा देवतया वाग् वै देवेभ्यः वेति अक्रामते ज्ञाय अधिष्ठमाना ते देवाः वाचि अपक्रान्तायामित्यपक्रान्तायां तूष्णीं ग्रहान् अगृह्णता सा अमन्यता वाग् अन्तः यन्ति वै माः इति सा आग्रयणं प्रतीयेति अगच्छति तद् आग्रयणस्य आग्रयणत्वमित्याग्रयणत्वं तस्मात् आग्रयणे वाग्विति सज्जते यत् तूष्णीं पूर्वे ग्रहाः गृह्यन्ते यथा सारि इयति मे आखः इयति न अवेति रास्यामि इति उपावसृजति इत्युपा अवसृजति एव तत् अध्वर्योः आग्रयणं यज्ञम् आरभ्येत्यारभ्य वाचमिति सृजते त्रिहिं करोति उद्गात्रे नित्युद्गात्रे एव तत् वृणीते प्रजापतिरिति प्रजापतिः वै एषा यत् आग्रयणः यत् आग्रयणं गृहीत्वा हिं करोति दिहिं करोति प्रजापतिरिति प्रजापतिः एव तत् प्रजा इति प्रजाः अवीति जिघ्रति तस्मात् वत्सम्
जातं गौः अभीति जिघ्रति आत्मा वै एषः यज्ञस्य यत् आक्रयणः सवने सवन इति सवने सवने अभीति गृह्णाति आत्मन् एव यज्ञं समिति तनोति उपरिष्टात् येति नयति अधस्तात् उपेति गृह्णाति प्रेति जनयति एव तद् ब्रह्मवादिनैति ब्रह्मवादिनः वदन्ति कस्मात् गायत्री कनिष्ठा छन्दसां सति सर्वाणि सवनानि वहति इति एषा वै गायत्र्यै वत्सहायत् आक्रयणः ताम् एव तद् अभिनिवर्तमित्यभिनिवर्तं सर्वाणि सवनानि वहति तस्मात् वत्सम् अपाकृतमित्यपाकृतं गौः अभिनीति वर्तते इन्द्रः वृत्राय वज्रम् उदिति अयच्छत् सः वृत्रः वज्रात् उद्यतादित्युत अभिभेदे सः अब्रवीत् मामे प्रीतिः अस्ति वै इदं मयि वीर्यं तद् ते प्रीति दास्यामि इति तस्मै प्रीति अगच्छते तस्मै द्वितीयम् उदिति अयच्छते सः अब्रवीत् मामे प्रीतिः अस्ति वै इदं मयि वीर्यं तद् ते प्रीति दास्यामि इति तस्मै उक्ष्यम् एव प्रीति अयच्छते तस्मै तृतीयम् उदिति अयच्छते तं विष्णुः अन्विति अधिष्ठता जहि इति सः अब्रवीत् मामे प्रीतिः अस्ति वै इदं मयि वीर्यं तद् ते प्रीति दास्यामि इति तस्मै उक्ष्यम् एव प्रीति अयच्छते तं निर्मायमिति निर्मायं भूतम् अहन्मे यज्ञः हि तस्य माया आसीत् यद् उक्षः लिख्यते इन्द्रियम् एव तद् वीर्यं यजमानः भ्रातृव्यस्य वृङ्क्ते इन्द्राय त्वाः बृहद्वत इति बृहदेवते वयस्पते इति आह इन्द्राय हि सहारां प्रीति अयच्छते तस्मै त्वाः विष्णवे त्वाः इति आह यत् एव विष्णुः अन्वतिष्ठते जनो अधिष्ठता जहि इति तस्मात् विष्णुम् अन्वा भजति जनो आभजति त्रिः निरुद्धे गृह्णाति त्रिः सः तं तस्मै प्रीति अयच्छते एषः ते योनिः पुनर्हविरिति पुनः हविः असि इति आह पुनः पुनरिति पुनः पुनः हि अस्मात् गृह्णातीति निः गृह्णाति चक्षुः वै यज्ञस्य यद् उच्यः तस्मात् उक्ष्यम् तं सोमाः आगन्तीत्यनु आगन्ति तस्मात् आत्मा चक्षुः अन्विति येति तस्मात् एकं यन्तं भवः अन्विति यन्ति तस्मात् एकः बहूनां भद्रः भवति तस्मात् एकः बह्वीः जायाः विन्दते यदि कामयेत अध्वर्युः आत्मानं यज्ञेशसेनेति अर्पयेयम् इति अन्तरा आहवनीयमित्याहवनीयम् उच्छाहविधानमिति हविधानम् उच्छातिष्ठन् अवेति नयेते आत्मानम् एव यज्ञेशसेनेति यज्ञायशसेना अर्पयति यदि कामयेत यजमानं यज्ञेशसेनेति यज्ञा यशसेना अर्पयेयम् इति अन्तरा सदो हविधाने इति सदः हविधाने तिष्ठन् अवेति नयेते यजमानम् एव यज्ञेशसेनेति यज्ञायशसेना अर्पयति यदि कामयेत सदस्यान् अर्पयेयम् इति सदः आलभ्येत्यालभ्य अवेति नयेते सदस्यान् एव यज्ञेशसेनेति यज्ञायशसेना अर्पयति आयुः वै एतद् यज्ञस्य यत् ध्रुवः ग्रहाणां गृह्यते तस्मात् आयुः ग्रहाणामिति प्राणानाम् उत्तममित्युत्तमम् ऊर्ध्वं दिवः अरतिं पृथिवी
व्याः इति अहमूर्धनम् एवायेनं समानानां करोति वैश्वानरं ऋताय जाताम् अग्निम् इति आह वैश्वानरं हि देवतया आयुः उभयतो वैश्वानर इत्युभयतः वैश्वानरः गृह्यते तस्मादेवभयतः प्राणा इति प्राणाः अधस्ताद् च उपरिष्टाद् च अर्थिनः अन्ये ग्रहाः गृह्यन्ते ध्रुवः तस्मात् श्रेयो वसीय आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानाथपत्यस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमान कल्याणः
చన్ను గుప్పలివి పూజగుండలు తీపుల మోవి తేనెలు తీరని మధుపర్కములు తీపుల మోవి తేనెలు తీరని మధుపర్కములు దాపుగా పెండ్లి ఆడరయ్యా తగుదగు మీకును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము పాడెదమిదనేము మాటలు మీకిద్దరికి మదన మంత్రములు నేటి తలబాలు మీలో మించు నవ్వులు మాటలు మీకిద్దరికి మదన మంత్రములు నేటి తలబాలు మీలో మించు నవ్వులు కాటమైన పులకలు కప్పుర వసంతాలు ఘాటమైన పులకలు కప్పుర వసంతాలు నీటున పెండ్లి ఆడరయ్యా నెరవేరే మీకును లక్ష్మి కళ్యాణము లీలతో పాడెదమిదనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము పాడెదమిదనేము
अवांगे प्राणयति प्राणः अन्येषां प्राणानामिति प्राणानाम् उपोक्तैत्युपउक्तेः अन्ये ग्रहाः साध्यन्ते अनुपोक्त इत्यनुपउक्ते ध्रुवः तस्मात् अस्मा अन्याः प्रजा इति प्रजाः प्रतिष्ठन्ति प्रतिष्ठन्ति मापुंसेन अन्याः असुराः वै उत्तरत इत्युत्तरतः पृथिवीं पर्याचिकीर्षन्निति पर्याचिकीर्षन्नेताम् देवाः ध्रुवेण अदृगम्हन् तद् ध्रुवस्य ध्रुवत्वमिति ध्रुवात्वां यद् ध्रुवः उत्तरत इत्युत्तरतः साच्यते धृत्यैः वै एतद् यज्ञस्य यद् ध्रुवः आत्मा होता यद् होत्रजमस इति होत्रजमसे ध्रुवम् अवनयति वानयति आत्मन् एव यज्ञस्य शिरः पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। जयलक्ष्मी वरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा పసనైన మీగడా పాల జల నిధిలోని పసనైన మీగడా పాల జల నిధి
పసనైన మీగడా మేలిమి తామెరలోని మిన్సువాసన పాలజల నిధిలోని పసనైన మీగడా మేలిమి తామెరలోని మిన్సువాసన నీలవర్ణునురముపై నిండిన నిధానమవై నీలవర్ణునురముపై నిండిన నిధానమవై ఏలేవు లోకములు మమ్మేలవౌమా ఏలేవు లోకములు మమ్మేలవౌమా అమ్మా జయలక్ష్మి వరలక్ష్మి సంగ్రామ వీరలక్ష్మి ప్రియురాలవై హరికి బెరసితివౌమా చందురుతో